साम्प्रतं स्वागतभाषणं करोति डॉक्टर नागरत्ना हेगडे भगिनी। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। सभायै नमः। अद्यतन कार्यक्रमस्य प्रधानः अंशः अस्ति रणधुरन्धरः शिवाजीविषयकः ग्रन्थः। तस्मिन् कार्यक्रमे अत्र मञ्चे वेदिकायां ये गण्याः आसीनाः सन्ति तेषां परिचयं स्वागतं च कर्तुम् अहमत्र उपस्थिता अस्मि। आदौ अस्माकं संसत् सदस्यः यद्यपि अत्र न उपस्थितः मार्गे अस्ति आगच्छन् अस्ति तेजस्वी सूर्यः। तेजस्वी सूर्यः संसत् सदस्यः अस्माकं बेङ्गळूरु दक्षिणक्षेत्रस्य युव जनप्रिय नायकः, संस्कृतज्ञः, संस्कृताभिमानी च। तस्य कृते अहम् अस्य कार्यक्रमस्य परतया स्वागतं व्याहरामि। अग्रे पुनः यदा आगच्छति तदापि तस्य विषये पुनः किञ्चित् वदिष्यामः। स्वागतं कुर्मः। अत्र अस्माकं मध्ये मञ्चे वेदिकायाम् आसीनः अस्ति श्री दिनेश कामत महोदयः। संस्कृतभारत्याः अखिल भारत संघटनमन्त्री अस्ति। तस्मै अपि स्वागतवचनानि उच्यन्ते। पुष्पदानं राङ्कवं च दत्वा तस्य स्वागतं करोतु इति अहं श्रीमन्तं लक्ष्मीनारायणमहोदयं प्रार्थयामि। राघवेन्द्रभट्टमहोदय अत्र धन्यवादः राघवेन्द्रभट्टमहोदयाय। अस्माकं मध्ये अपरः महाभागः अस्ति श्रीमान् सत्येश बेल्लूर महोदयः। अयं महोदयः कविः, प्रख्यातलेखकः। 25 अधिकाः ग्रन्थाः अनेन रचिताः। नम्यजीवी इति अंकितनाम्ना सहस्राधिकाः कविताः अनेन रचिताः सन्ति। मैनेजमेंट, सामान्यतः मैनेजमेंट विषये सर्वेपि आङ्ग्लभाषायामेव उपन्यासं यच्छन्ति, किन्तु अस्य महोदयस्य सतेश महोदयस्य वैशिष्ट्यं सः कन्नडभाषया मैनेजमेंट यद् निर्वहणशास्त्रम् इति वदामः तस्मिन् विषये सः उपन्यासं ददाति। इदानीं बहवः उपन्यासं यच्छन्ति, किन्तु आदितः एषः प्रयत्नं कृतवान् कन्नडभाषया बहूनि मैनेजमेंट पदानि, तत्र टेक्निकल वर्ड्स इति यद् वदामः तादृशानां पदानाम् अनुवादमपि सः कृतवान् अस्ति। अस्य वैशिष्ट्यं सः कन्नडेन तादृश उपन्यासं करोति। अपि च कन्नडोत्सवः इति नृत्यनाटकं तत् तेन रचितं। तद् नाटकं बहवः रङ्गभूमौ तस्य अभिनयं कृतवन्तः सन्ति। कन्नडोत्सव इति नाटक रङ्गं प्रति आनीतः। एतस्मै महाभागाय अहं स्वागतवचनानि व्याहरामि। तस्मै महोदयाय अपि पुष्पं राङ्कवं च ददातु इति अहं राघवेन्द्रमहोदयं प्रार्थयामि। राघवेन्द्रमहोदय धन्यवादः। अत्र वेदिकायाम् अपरा अभ्यागता वर्तते श्रीमती सविता याजी भगिनी अस्ति। इयं महाभागा याजी प्रकाशनस्य संस्थापिका। याजी प्रकाशनतः एव अद्य अयं ग्रन्थः लोकाय अर्प्यमाणः अस्ति। 100 पुस्तकानि याजी प्रकाशनेन प्रकाशितानि। यद्वयं सेञ्चुरी इति वदामः शतकं, तत्र 100 पुस्तकानि याजी प्रकाशनेन प्रकाशितानि सन्ति। अद्यतन ग्रन्थः रणधुरन्धरः इति ग्रन्थः 1,100तमः ग्रन्थः अस्ति याजी प्रकाशनस्य। याजी महाभागाय गौरवसमर्पणं करोति इति सुपर्णा भट्ट महोदय भगिनीम् अहं प्रार्थयामि। धन्यवादः सुपर्णा भगिनी। अद्यतन कार्यक्रमस्य रणधुरन्धर पुस्तकस्य ग्रन्थस्य कृतेः च रचयिता अस्ति श्रीमान् गुरुप्रसाद भट्ट महोदयः। तस्मात् कारणात् एव अद्य अयं कार्यक्रमः जायमानः अस्ति। अस्य विषये बहु न वक्तव्यमिति मम आदेशः अस्ति, अहं पालयामि।
अयं गुरुप्रसाद भट् महोदयः छत्रपति नाकण्डन्ते शिवाजी ग्रन्थं रचितवान्। प्रथमः ग्रन्थः यशस्वितया प्रसारः जातः। तस्य द्वितीयं मुद्रणं पुनर्मुद्रणमपि जातमस्ति। अद्य लोकाय अर्प्यमाणः ग्रन्थः यः रणधुरन्धरः अस्ति तस्य द्वितीयः ग्रन्थः अस्ति रणधुरन्धरः। गुरुप्रसाद वर्याय अपि गौरवं समर्पयतु इति अहं लक्ष्मीनारायणमहोदयं प्रार्थयामि। धन्यवादः। वेदिकायाम् अपरा महोदया भगिनी अस्ति, श्रीमती सुपर्णा भट् वर्तते। श्रीमतः गुरुप्रसाद महोदयस्य धर्मपत्नी एषा भगिनी सुपर्णा भगिनी। एतस्याः वैशिष्ट्यम् एषा भगिनी समग्रां भगवद्गीतां कण्ठपाठं कृतवती अस्ति। तस्यै अपि अहं स्वागतं व्याहरामि। पुष्पं राङ्कवं च ददातु, गौरवसमर्पणं करोतु इति अहं सविता याजी महाभागां प्रार्थयामि। कृपया आगच्छतु महोदया। वीणा भट् तथैव अत्र कार्यक्रमम् आयोजितवद्भ्यः अत्र उपस्थितेभ्यः सर्वेभ्यः अपि स्वागतवचनानि उक्त्वा विरमामि। धन्यवादः। धन्यवादाः भगिनी। इदानीं स्वातन्त्र्यवीरेण विनायक दामोदर सावर्कर महोदयेन लिखितस्य प्रभो शिवाजीराज इत्यस्य गीतस्य गायनं करोति श्रीमती वाणी श्रीश भगिन्याः सङ्गीतशिष्यवृन्दः। हे हिंदू शक्ति संभूत दीप्तितम तेजा, हे हिंदू तपस्या पूत ईश्वरी ओजा, हे हिंदू श्री सौभाग्य भूतिका साजा, हे हिंदू नृसिंह प्रभो शिवाजी राजा, हे हिंदू नृसिंह प्रभो शिवाजी राजा, प्रभो शिवाजी राजा। कर हिंदू राष्ट्र हेतु ते वंदना, करी अंतःकरण तुझा अभिनंदना, तव चरणी भक्तीच्या चर्ची चंदना, गूढाशा पुरविद्यान कटोषक तोजा, हे हिंदू नृसिंह प्रभो शिवाजी राजा, हे हिंदू नृसिंह प्रभो शिवाजी राजा, प्रभो शिवाजी राजा। श्री रामदास शिरडुलवी, जी बुद्धि बादशाह राज शत्रु जाजुलवी, जी युक्ति कुटानी तीत कला जी बुडवी, जी शक्ती भरामत्तास पडतली तुडवी, जी शुद्धी हेतुची कर्मी राहू दे, जी बुद्धी भाग्यदा जीवा लाभ दे, जी शक्ती शोणिता माझी वाहू दे, दे मंत्र दिले समर्थे तुझ्या, हे हिंदू नृसिंह प्रभो शिवाजी राजा, हे हिंदू नृसिंह प्रभो शिवाजी राजा, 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 प्रभो शिवाजी राजा। महोदयः उपायनं ददाति, प्रोत्साहनं स्वीकुर्वन्तु इति प्रार्थये।
विश्वास